श्रृङ्गारासनगर्भितानलशिखां सौङ्क्लीं कलां बिभ्रतीं सवर्णां भरधारिणीं वरसुधां दौत्वां त्रिणोत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां सद्भूषितामोज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीम् ॐ मुक्ताविद्रुमहेमानीलधवलाश्रैर्मुक्तैः युक्तामिन्दनुबध्नरत्नमकुटां तत्त्वार्धवर्णात्मिकां गायत्रीं वरदाभयाङ्कुशं कलां शुभ्रं कपालं गदं शृङ्गचक्रमदारविन्दयुगलं हस्तैर्वहन्तीं भजे ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् महामायां महाविद्यां सर्वशक्तिस्वरूपिणीं भक्तानामिष्टदात्रीं च रेणुकां वह्महं भजे ॐ श्री रेणुकासुमदग्ने नमो नमः इति चामरं वीचयामि